व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य सप्तमाध्यायस्य चतुर्थपादस्य विचारः प्रचलति। अद्य यत् सूत्रं पूर्वं व्याख्येयं वर्तते तत् सूत्रमस्ति ऋग्रीदुपधस्य च। एतस्य सूत्रस्य विषये तावत् काशिकाकारः वदति यत् अत्र काशिकाकारः प्रतिपादयति यत् ऋदुपधस्य अंगस्य यः अभ्यासः तस्य रीक आगमः भवति यङ् यङ् लुकोः। अर्थात् ऋदुपधकः यः धातुः तस्य अंगसंज्ञकस्य यः अभ्यासः तस्य अभ्यासस्य रीक इति आगमः भवति यङि परे यङ् लुकि च परे। यथा वरिवृत्यते इति रूपं वरिवृध्यते इति रूपं वर्तते यङन्तस्य। अत्र वृत्वर्तने वृद्धवर्धने धातु भवतः तत्र यङ् प्रत्ययः वृतया वृधया इत्यवस्थायाम् अत्र द्वित्वे अभ्यासादिकार्ये कृते सति अर्थात् वा व्रीत वा व्रीध इति भवति। अनेन रीकागमाभ्यासस्य भवति कित्वात् अन्ते भवति इति कृत्वा वरिवृतय वरिवृधया धातुसंज्ञायां जातायां लटि आत्मनेपदत्वात् अत्र त प्रत्यये ठितान्वे एत्वे सति वरिवृत्यते वरिवृध्यते इति रूपं भवति। एवं यङ्लुकि अत्र सति तत्र व्रीत इत्यवस्थायां व्रीध इत्यवस्थायाम् अत्र द्वितीय अभ्यासादिकार्ये रीगागमे वरिवृत इति भवति। अनन्तरम् अत्र वरिवृत ति वरिवृत वरिवृद्ध ति इत्यवस्थायाम् अत्र शप् भवति शपः लुक् भवति अदादिगणे अत्र एतस्य पाठस्य सत्त्वात्। अनन्तरं तत्र अत्र ईडागमे वरिवृतीति एवं वरिवृधीति इति रूपम् अत्र जायते। एवं वरिवृतीति वरिवृधीति एवं नृ धातुः नरि नृत्यते नरि नृतीति एवं रूपेण रूपं भवति। ऋग्रतवतः इति वक्तव्यम्। अर्थतः ऋतवतः ऋक् भवति इति कथनीयम्। तेन अत्र इहापि यथा स्यात् वरिवृश्च्यते ओ वृश्चुच्छेदने धातु एवमेव प्रच्छ धातु अत्रापि यङ् यङ् लुकि च अत्र ऋगागमे सति वरिवृश्च्यते परिपृच्छते वरिवृश्चीति परिपृच्छीति इति रूपे भवतः अनयोः धातवोः एवं रूपेण काशिकाग्रन्थे तस्य प्रतिपादनं वर्तते। पश्यामस्तावत् भाष्यकारः कीदृशं व्याख्यानं करोति। भाष्यकारः अधिकमत्र तु न वक्ति। ऋग्रतवतः संयोगार्थम् इति वार्तिकमेव प्रस्तौति। संयोगार्थम् अर्थात् संयोगान्तः यः धातुः तदर्थम् अत्र तावत् ऋगागमं विधानार्थम् अत्र ऋग्ऋत्वतः संयोगार्थं ऋत्वतः अर्थात् ऋकारवान् यः धातुः
तस्यापि स्यात् प्रयोजनं किमर्थ संयोगार्थं संयोगान्ताः प्रयोजयन्ति अर्थात् संयोगान्ताः ये धातवः सन्ति यदा अत्र संयोगान्तः धातुः भवति अत्र ओ वृश्चु छेदने प्रच्छ धातुः भ्रज धातुः अत्रापि स्यात् तदर्थम् अत्र कृतं वर्तते फलतः अत्र ऋकारवान् धातुः अत्र ओ वृश्चु छेदने प्रच्छ इति धातुः वर्तते अत्रापि सम्प्रसारणे सति पृच्छ इति जायते एवं भ्रस्य धातु अत्र सम्प्रसारणाधिकारे कृते भृज्य इति भवति तत्र संयोगान्तः एते धातवः वर्तन्ते अरितवन्तः अपि वर्तन्ते इति कृत्वा अत्र कार्यं स्यात् तथा अत्रापि ऋगागमः स्यात् एतदर्थं ऋगृतवतः संयोगार्थम् इति वार्तिकम् अत्र स्वीकरणीयम् एतत् वार्तिकविषये तावत् न किमपि व्याख्यानं वर्तते कैयटस्य किन्तु नागेशः अत्र कथयति अपूर्वमेव इदं न तु ऋदुबधस्य इति स्थाने उत्तरार्थं तस्य आवश्यकत्वात् तात्पर्यं किमस्ति एतस्य अर्थात् अत्र तत्र ऋगृदुपधस्य च इति सूत्र विषये एव ऋगृतः संयोगार्थम इति सूत्र करणीयम् एवं नास्ति किल अवश्य ऋगृदुपधस्य च इति एकं वाक्यं सूत्ररूपम् अपरं वर्तते तदपेक्षया संयोगादि धातुषु तत्र ऋकारवत्सु अत्र कार्य विधानाय अपूर्वम इदं वाक्यमेव कल्पते वार्तिककारेण अतएव अपूर्वमेव इदं न तु ऋदुपथस्य इत्यस्थाने उत्तरार्थं कथमिति उत्तरार्थं तस्य आवश्यकत्वात् एवं रूपेण अपूर्व वचनं रूपेण एतत् वचनम् अंगीक्रियते भाष्यकारेण तु क्रियते एव वार्तिककारेण तु कथ्यते एव अत्र नागेशो अपि तस्य समर्थनं विदधाति इत्यर्थः अग्रे तावत् अपरं सूत्रं वर्तते ऋग् ऋकौ च लुकि इति सूत्रं वर्तते एतत् सूत्रस्य व्याख्यानं कुर्वन् तावत् काशिकाकारः कथयति यङि लुकि केवलं यङ लुकि विषये एतस्य सूत्रस्य प्रवृत्तिर् भवति न तु यङि यङ लुकि ऋदुपथस्य अङ्गस्य यः अभ्यासः तस्य ऋक् इति ऋक् इति एतौ आगमौ भवतः अत्र च इति ऋग् ऋकौ च चकारात् ऋक् आगमोऽपि भवति यदा अत्र नृत तत्र नृत धातुः वर्तते नृ धातुः अत्र नृ धातुः अत्र यङ्लुक् भवति नृ धातुः अस्मात् तिप् प्रत्ययः द्युताभ्यासादिकर्ये सति न नृ ति इत्यवस्थायाम् अत्र अनेन सूत्रेण ऋकागमः भवति ऋकागमे अत्र उकारस्य तत्र ककारस्य च इति संज्ञा जायते तेन रेफ मात्रम् अवशिष्यते तेन नर तत् नर नृति इति भवति गुणो यङ्लुकोः इति सूत्रेण अत्र गुणे नर नर्ति इति रूपं भवति एवमेव यदा ऋगागमः तर्हि नरि नर्ति भवति यदा रीगागमः तर्हि नरी नर्ति इति भवति एवं रूपत्रयं सिद्ध्यति एवं व्रीवर्णे धातु वर्वर्ति वरिवर्ति वरीवर्ति अत्रापि तथैव भवति अत्र प्रश्नः भवति यत्र ऋक् इत्यत्र यः उकारः वर्तते स कथं भूतः अत्र यथा नरि नर्ति तथा नरु नर्ति इति भवतु न तदा उच्यते ऋक् इत्यत्र उकारः उच्चारणार्थः एव वर्तते अग्रे तावत् वार्तिकं भवति मर्मृज्यते मर्मृज्यमानास इत्युपसंख्यानम् अत्र मर्मृज्यते अत्र मृज धातुः वर्तते अत्र यङि अत्र ऋगागमः भवति अत्र निपातनात् ऋगागमः तेन मर्मृज्यते एवं मर्मृज्यमानास मानासः अत्र मर्मृज्यमानासः इत्यत्र
स्वरूपं कथं भवति इति तावत् अत्र विचार्यते। यतो हि अत्र तावत् अत्र तावत् एवं प्रश्नः भवति यत् म मृज्यते इत्यवस्थायां ऋग् लुक् इच्छा इति सूत्रेण अत्र कथं न भवति। अनेन सूत्रेण ऋगागमः स्यात्। पृथक्तया मरमृज्यते मरमृज्यमानास इति वार्तिकस्य कथनं किमर्थं वर्तते इति प्रश्नः तत्र आयाति। तद्विषये अत्र उच्यते यत् अत्र तावत् लुक् विधीयमानः ऋग् यगि न प्राप्नोति। लुक् विधीयमानः यः ऋगागमः सः यङि न प्राप्नोति इति कृत्वा अत्र यङि परे अत्र ऋगागम विधानः एतत् उच्यते। यतो हि ऋग् ऋकौ लुकि च अत्र यङ् लुकि एव एतस्य ऋगागमस्य प्रवृत्तिर्भवति न तु यङि इति कृत्वा अत्र तथा विधानाय एतत् पृथक्तया कल्पितं वाक्यं वार्तिककारस्य वर्तते। एवं मर्मृज्यमानासः मर्मृज्यमानाः इति भवति। वेदे तावत् मर्ज्यमानासः इति भवति। जैसे रसुक् इति असुगागमः भवति मर्मृज्यमानासः इति भवति। एवं रूपेण अत्र कल्पितं वर्तते। अत्र तावत् भाष्यकारः कीदृशं व्याख्यानम् एतस्य करोति तावत् विचार्यते। भाष्यकारस्तावत् एतद्विषये कथयति यत् मर्मृज्यते मर्मृज्यमानास इति चोसंह इति केवलम् एतदेव वार्तिकमत्र प्रस्तौति, अधिकं न वक्ति। कथमिति सूत्रार्थस्य स्वत एव स्पष्टत्वात्। अतएव मर्मृज्यते मर्मृज्यमानास इति चोपसंख्यानं कर्तव्यम् एवं रूपेण अथ वार्तिकारः वदति। मर्मृज्यते मर्मृज्यमानास इति प्रयोगो अपि अत्र दत्तौ वर्तेते। एतस्य व्याख्यानं कैयटः तथैव करोत्। यद् ऋगौ अत्र यङ्लुकि भवति, ऋग् विधीयमान यङ्लुक् विधीयमान ऋक् अत्र यङि न प्राप्नुयात्, एतदर्थम् अत्र पृथक् वचनं कृतं वर्तते। नागेशेन अत्र किमपि नोक्तम्, अतः एतदेव व्याख्यानम् एतस्य अङ्गीकरणीयम्। अत्र अग्रे सूत्रं वर्तते ऋतश्च। ऋतश्च इति सूत्रं तावत् किं कथयति, किं तात्पर्यम् एतस्य वर्तते तद्विषये काशिकाकारः वदति। ऋकारान्तस्य अङ्गस्य यः अभ्यासः तस्य ऋक् ऋक् एतौ आगमौ भवतः ऋक् च यङ् लुक्। ऋकारान्तः यः धातुः, अतएव ऋकारान्तस्य अङ्गस्य यः अभ्यासः इत्युक्तं वर्तते। तस्य अभ्यासस्य ऋगागमः ऋगागमः चकारात् ऋकागमः भवति। यथा अत्र क्री धातुः वर्तते। क्री धातोः अत्र यङ् लुकि तत्र लट् लकारे तिप् प्रत्यये क्रीति इत्यवस्थायां द्वितीय अभ्यासादिकारे कृते च क्री इति भवति। अत्र अभ्यासः ऋकारान्तस्य अङ्गस्य अभ्यासः भवति च इति, तस्य ऋक् आगमः भवति। ऋत् ऋकारस्य ककारस्य संज्ञा लोपे च कृते सति चर् क्रीति इति भवति। गुणो यः लुङि सति यणि गुणे सति चर् कर्ति एव। एवमेव ऋगागमे चरि कर्ति, ऋकागमे चरी कर्ति। एवं ह्रीहरणे धातोः जरहर्ति जरिहर्ति जरीहर्ति। अत्र तपरकरणं वर्तते, अर्थात् यः धातुः ह्रस्व ऋकारान्तः तस्य विग्रहणम्।
यश्च धातुः दीर्घ रीकारान्तः तस्य ग्रहणम् अत्र न भवति। अत्र क्री विक्षेपे यः धातुः वर्तते सः दीर्घ रीकारान्त तस्य ग्रहणं न भवति। अतएव तपरकरणं किं किरते चाकर्ति अत्र भवति। अत्र अभ्यासस्य दीर्घे सति अत्र चाकर्ति इति भवति। अतएव अत्र एका कारिका अपि अत्र प्रयुक्ता वर्तते। किरति चरकरीतान्तं पचतीत्यत्र यो नयेत् प्राप्तिज्ञं तमहं मन्ये प्रारब्धस्तेन संग्रहः। अत्र चरकरीतान्तं कृतिं पचति इत्यत्र यः नयेत् तम अहम प्राप्तिज्ञं मन्ये तेन प्रारब्धः संग्रहः इति एतस्य सूत्रस्य तात्पर्यं वर्तते कारिकायाः। अत्र तावत् तात्पर्यं किमस्ति अर्थात् चाकर्ति इति रूपं क्री धातुः भवति। अत्र क्री धातोः अत्र उपलक्षणं वर्तते। न केवलं क्री धातु क्री विक्षेपे क्री निकरणे इति धातु एतस्यापि तत्र रीकारान्तस्य अत्र ग्रहणं वेदितव्यम्। तेन चरकरीतान्तम् इत्यत्र यङ् लुगन्तम् इत्यर्थः। यङ् लुक एव अत्र एषा संज्ञा चरकरीतम् इति भवति। एवं चरकरीतान्तं यलुगन्तान्तम् इत्यर्थः। पचति इत्यत्र यो नयेत् अर्थात् लट् प्रथम पुरुषस्य एकवचनं पचति एतदपि उपलक्षणार्थमेव। अर्थात् न केवलं प्रथम पुरुषे एकवचनस्य ग्रहणं भवति अन्येषामपि ग्रहणं भवति। वचनानन्तराणापि अत्र ग्रहणं भवितुमर्हति। तेन अत्र क्री इत्येवम् आदिकं रीकारान्तं यो लट् लकार प्रथम पुरुष की वचनादौ चाकर्ति इत्येव रूपेण रूपाणि प्रापयेत् अर्थात् सम्पादयेत् तम अहं प्राप्तिज्ञं मन्ये। प्राप्तिज्ञ इत्यस्य किं प्राप्तिं जानाति इति प्राप्तिज्ञः। इह ऋगादीनां प्रकृतत्वात् तत्प्राप्तिं यो जानाति स एव प्राप्तिज्ञः वेतव्यः। तम प्राप्तिज्ञं मन्ये अर्थात् सः यं लुकि विषये यगन्त विषये रूपं जानाति इति मन्ये। तत्रेयं प्रापित प्रकरण सामर्थ्यात् अंग विशेषणं रितः अर्थः ऋकारान्तस्यैव प्राप्तिर्भवति अर्थः दीर्घ ऋकारान्तस्य अप्राप्तिरर्थः तत् ऋगादीनां प्रवृत्तिर्न भवति इति तात्पर्यम्। तथा च अप्राप्तिः किरते ऋगादीनाम् इति ऋगादीनाम् अप्राप्तिः भवति। तो एवं सूत्रमिदं व्याख्यातं काशिका ग्रन्थे। अस्तु तावत् वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः अत्र विषये किं वदति? भाष्यकारः कथयति किमिदं ऋकारग्रहणम् अंगविशेषणं ऋकारान्तस्य अंगस्य इति आहोषित अभ्यासस्य विशेषणं ऋकारान्तस्य अभ्यासस्य इति प्रश्नः अत्र उत्थापितः। ऋतस्य इति सूत्रं वर्तते। ऋतस्य इत्येतस्मिन् सूत्रे तावत् ऋग्-ऋकौ लुकि च अत्र ऋग्-ऋकौ लुकि च इति सर्वम् अनुवर्तते। चकारात् तथा रीगागमपि अनुवर्तते। तेन अत्र प्रश्नः ऋकारग्रहणम् अत्र अंगविशेषणम् अर्थात् ऋकारान्तस्य अंगस्य यः अभ्यासः तस्य अभ्यासस्य रुक् ऋक् एते आगमः भवन्तु नाम अथवा अभ्यास विशेषणम् ऋकारान्तस्य अभ्यासस्य एते आदेशाः एते आगमः भवन्ति। किमत्र कल्पनीयम्?
भाष्यकारः पूर्वं प्रस्तौति अंगविशेषणम् इत्या। अंगविशेषणं भवति तेन ऋकारान्तस्य अंगस्य यः अभ्यासः तस्य अभ्यासस्य रुक् ऋक् रीक् एते आगमः भवन्तु। तत्रापि प्रश्नः भवति कथं भवान् इत्थं कथयति अंगस्य विशेषणं न तु अभ्यासस्य। तदा कथयति यदयं तपर्करणं करोति ऋतश्चिति तपर्करणं करोति तद् ज्ञायते अंगविशेषणं। तत्र कथं कृत्वा ज्ञापकं भवति उच्यते नहि कश्चित् अभ्यासे दीर्घः अस्ति यदर्थं तपर्करणं क्रियते। यतो हि अभ्यासे यदा दीर्घः स्यात् ह्रस्व इति सूत्रेण ह्रस्व स्यात्। तर्हि सर्वत्र ऋकारः भवत्यपि तर्हि तत्र ह्रस्वः भवति फलतः तत्र तपर्करणं व्यर्थं स्यात्। तपर्करणं यद् वर्तते तत्र दीर्घादीनां वारणार्थं वर्तते अर्थात् ह्रस्वभिन्नानां बाधकं भवति वारकं भवति। अतः तपर्करणम् अत्र व्यर्थं स्यात्। अतः अत्र यत् तपर्करणं वर्तते तेन ज्ञायते यत् अभ्यासस्य विशेषणम् अत्र ऋत इति पदं नास्ति अपि तु अङ्गस्य विशेषणं। तेन ऋकारान्तस्य अङ्गस्य यः अभ्यासः तस्य रुक् ऋक् रीक् एते आगमः भवन्ति। तदा पुनः अत्र प्रश्नः भवति अथ अङ्गविशेषणे ऋकारग्रहणे सति तपर्करणे किं प्रयोजनं। यदा अङ्गविशेषणं भवति ऋकारग्रहणं तर्हि तत्र तपर्करणस्य प्रयोजनं किं वर्तते। तदा उच्यते यत्र दीर्घः ऋकारः तत्र न भवति यथा अत्र क्री विक्षेपे ग्रीनिगरणे एतेषां धातूनां ग्रहणं न भवति अर्थात् तत्र रुक् ऋक् रीक् एते आगमः न भवन्ति। अत्र प्रकृतेः अङ्गस्य दीर्घऋकारान्तत्वात् तेन चाकर्ति चाकीर्तः चाकिरति इत्येव रूपं भवति। चर्कर्ति चर्करीतः चर्किरति इति न भवति। अतएव अत्र या कारिका तत्र उदाहरणसा भाष्यस्था कारिकैव किरति चर्करीतान्नं पचित् इत्यत्र यो नयेत् प्राप्तिज्ञं तमहं मन्ये प्रारब्धस्तेन संग्रहः। अत्र तावत् एषा कारिका पूर्वं व्याख्याता तदेव व्याख्यानम् अत्रापि बोद्धव्यम्। अत्र एतद्विषये तावत् कैयटः किञ्चित् वक्ति। कैयटः कथयति यद्यपि अभ्यास विशेषणे भूतपूर्व दीर्घ निवृत्त्यर्थं तपर्करणं भवितुमर्हति तथापि मुख्य कल्पना संभवे गौणी कल्पना किमिति आश्रियते इति मत्वा भाष्यकारेण अंग विशेषणं ऋतः इत्याश्रितम्। अत्र किरतिं चार्करीतान्तं पचति इत्यत्र योने तत्र अपि भवति पचति इत्यत्र लटः उपलक्षणं तेन लटि च चाकर्ति इत्यादि रूपाणि कीर्तिं यो नयेत् अर्थात् तद् स्वरूपमेव भवति। अत्र प्राप्तिज्ञम् इति वर्तते तस्य अर्थं विदधाति। तपर्करणात् अंग विशेषणं ऋत इति तेन ऋगादीनां विषय विभागेन या प्राप्तिः तां जानाति सः प्राप्तिज्ञः कथ्यते। अत्र यद् उक्तं प्रारब्धस्तेन संग्रह इत्यस्य किं तात्पर्यम्। संग्रहणं संग्रह केषां संग्रह साधु शब्द राशेः संग्रह स तेन प्रारब्धः योग्यतातिशयोद्भावनेन स्तूयते प्रशंस्यते इत्यर्थः। एवं भाष्यग्रन्थः एतत्सूत्र विषयकः अत्र व्याख्यातः। अधुना तावत् अग्रे यत् सूत्रं वर्तते तत् सूत्रमस्ति सन्वल्लघुनि चङ् परे नग् लोपे। एतस्य सूत्रस्य अतीव शोभनं व्याख्यानं काशिकाकारेण अत्र विहितं वर्तते। तद्व्याख्यानं वयं कथयामः। एतद्विषये अत्र कथयति तावत् काशिकाकारः लघूनि धात्वक्षरे परतः यः अभ्यासः तस्य चङ् परे णौ परतः सनीव कार्यं भवति अनगलोपे अर्थात् अगलोपे भवति। सनीव कार्यम् अर्थात् सनि परे यत् कार्यं तत् णौ अपि भवति इति तात्पर्यं वर्तते।
लघुनि धात्वक्षरे परतः यः अभ्यासः यतो हि अत्र चङ् प्रत्ययस्य अत्र सत्वात् अत्र द्वित्वादिकार्यं भवति यतः योऽभ्यासः तस्य चङ् परे णौ अर्थात् चङ् परः यस्मात् एवं भूते णौ परे सनीव कार्यं भवति अर्थात् सनि परे यानि कार्याणि भवन्ति तानि कार्याणि अत्रापि भवन्ति कानि च तानि कार्याणि सन्यतः इत्युक्तम् सन्यतः इति सूत्रेण अत्र इत्थं भवति चङ् परेऽपि तथा स्यात् चङ् परेऽपि तथा भवति एवं तत्र दीर्घो लघु इति दीर्घा भवति सोऽपि तथा स्यात् एतदर्थम् अत्र कथितं भवति तेन अचीकरत् अपि पचत् एतानि रूपाणि भवन्ति ओः पुयण् जे परे इत्युक्तम् ओः पुयण् जे परे तत्र चङ् परे अत्र ईत्वे सति अपि पव भवति अलील भवति अजीज भवति अत्र कार्यं जायते एवं स्रवति शृणोति द्रवति प्रवति प्लवति च्यवति नाम वा इत्युक्तम् चङ् परे अत्रापि ईत्वे सति असिस्रवत् असुस्रवत् वैकल्पिका प्रवृत्ति अत्र भवति विकल्पेन इत्थं जायते यदा इत्थं तत्र असिश्रवत् यदा इत्थं न भवति न असुश्रवत् एवं अशिष्यत् अशुश्रवत् इति भवति एवं अधिद्रवत् अदुद्रवत् अपिप्रवत् अपुप्रवत् यतो हि अत्र श्रु धातुः श्वी धातुः श्रु धातुः द्रु धातुः पुरु धातुः एवं प्लु धातुः अपिप्लवत् अपुप्लवत् एवं च्यू धातुः अचिच्यवत् अचुच्यवत् एतानि रूपाणि अत्र दत्तानि लघूनि किं लघुनि परे लघुनि धात्वक्षरे परे अथ तक्षत अत्र अथ तक्षत् अर्रक्षत तक्षु धातुः भवति रक्ष धातुः भवति एवं तत्र जागृ धातुः अजजागरत् अत्र तु न भवति तत्र लघुपरत्वात् लघुनि धात्वक्षरे परतः इति स्वरूपस्य अत्र असत्वात् अत्र केचित् ग शब्दं लघुम आश्रित्य सन्वद्भावम् इच्छन्ति कुत्र जागृ इत्यत्र ग शब्दं लघुम आश्रित्य सन्वद्भावम् इच्छन्ति सर्वत्रैव लघोः आनन्तर्यम् अभ्यासेन नास्ति इति व्यवधानेऽपि वचन प्रामाण्यात् भवितव्यम् इति तस्य कथनं वर्तते तद्विषये अत्र ग्रन्थकारः कथयति तदसत् एतत् कथनं तत्र शास्त्रसम्मतं तर्कसङ्गतं च नास्ति कथमिति यतो हि अत्र येन व्यावधानं तेन व्यवहितेऽपि वचनप्रामाण्यात् इति परिभाषया केवलम् एकस्यैव व्यवधानं सहम् एकातिरिक्तस्य व्यवधानम् असम्भवं तत्र असहम् तेन एकेन व्यवधानाश्रिते न तु पुनः अनेकेन व्यवधानम् अत्र न भवति अतः अत्र नाङ्गीक्रियते अत्र प्रश्नः भवति यदा एकेन व्यवधानं भवितव्यम् इति भवान् वदति तर्हि अचिक्षणत् इति कथं भवति अत्र क्षणधातुः वर्तते तस्य द्वित्वाभ्यासाधिकारी सति अचिक्षणत् इति भवति कथमत्र स्यात् तदा उच्यते आचार्यप्रवृत्तिर्ज्ञापयति भवति एवं जातीयानाम् इत्थम् अत्र क्षणधातुः यः वर्तते एवं जातीयानां क्षणादीनाम् अत्र इत्थं भवति यदयं तद्बाधनार्थं स्मरत्यादीनाम् अत्र अत्वं विदधाति तेन ज्ञायते एवं भूतानां धातूनाम् अत्र इत्थं भवति प्रश्नः भवति अत्र चङ् परे इति किम् चङ् परे इति कथनस्य कः आशयः उच्यते अत्र अहं पपच् अत्र तु चङ् परता नास्ति अतः अत्र न भवति परग्रहणं किमर्थं चङ्गेव केवले मा भूत् अचकमत् अर्थात् णेरपि आवश्यकता वर्तते तदैव भवति चङ् परेणौ केवलं चङ् परे एव न स्यात् अतः अत्र ग्रहणं भवति अनवलोप इति किम् अच कथयत् अत्र कथ धातुः वर्तते कथ इत्यत्र थकारः सो तत्र अकार वर्तते अत्र अकारस्य लोपः भवति तदा अच कथत् इति रूपं जायते फलतः अत्र अवलोपित्वात् तत्र प्रवृत्तिर्न भवति
दृशतम आख्यातवान अदृश्यत इत्यत्रापि तथैव वादितवन्तं प्रयोजितवान इति अविवदत् इत्यत्र यः असौ णौ णेर्लोपः नासौ अवलोपः इत्याश्रियते। अत्र यत्र णेर्लोपः भवति तेन णेर्लोपः अवलोपत्वेन नाङ्गीक्रियते। किं कारणं? चङ् परे इति णि जातेर्निमित्तत्वेन आक्षेपात्। चङ् परे णौ इति णि तत्र णित्व जातेर्ग्रहणं भवति। अत्र यदा तत्र प्रेरणार्थकः णिज वर्तते अस्य तत्र तावत् एकः णिच तत्र स्वार्थिकः वर्तते तद्विषये एतत् कथनं वर्तते। तेन णित्व जातेर्निमित्तत्वेन आक्षेपात् ततः अन्यस्य अकः लोपः परिगृह्यते। अर्थात् णेर्भिन्नः यः अग्लोपः तत्रैव एतस्य प्रवृत्तिर्न भवति। मीमादीनामत्र ग्रहणात् अत्र सनिमीमा इत्यत्र मीमादीनाम् अत्र ग्रहणात् तथा भाव्यते। तेन सन्वद्भावेन अभ्यासलोपः न भवति। यत्र सन्वद्भावः भवति तत्र अभ्यासलोपः न भवति इति उक्तं भवति। किंच सनवत् इति सनाश्रयं कार्यम् अतिदिश्यते। सन्वद्भावेन किं भवति? सनाश्रयं कार्यम् अर्थात् सन निमित्तकं यत् कार्यं तत् सर्वं भवति तत् अतिदिश्यते। न च लोप सनमेव अपेक्षते। अत्र न च लोपः सनम एव अपेक्षते। किं तर्हि इस भावाद्यपि अर्थात् यत्र इस भवति तादृशः सनः अपि अत्र इस भावाद्यपि तदभावात् अमीमपत् इत्यादौ अभ्यासलोपो न भविष्यति। तात्पर्यं किं वर्तते? न च लोपः सनम एव अपेक्षते। लोपः केवलं सनम न अपेक्षते अपितु इस भावम् अपि अपेक्षते। तात्पर्यं यत् इस भावः भवति लोपश्च भवति तस्यैव अत्र ग्रहणम् अत्र न क्रियते इत्यर्थः। यानी इप्सति इत्यत्र यथा अत्र अभ्यासस्य लोपः इस भावो भवति तेन अत्र तस्यैव ग्रहणं क्रियते अन्यस्य न क्रियते। एवं एतस्य तात्पर्यं वर्तते। यतोहि अत्र तत्र तावत् उक्तं वर्तते अत्र लोपोऽभ्यासस्य एतद् विषये अत्र कथितमस्ति। एवं एतत् सूत्रस्य व्याख्यानं काशिका ग्रन्थे वर्तते। अधुना वयं भाष्यग्रन्थं विचारयामः एतत् सूत्रविषयकम्। भाष्यकारः अत्र कथयति तावत् एकस्मान् न भवति अज जागरत् अत्रापि त्वं स्यात् दीर्घः स्यात् तदा उच्यते। अत्र एव न भवति लघुनि चङ् परे इत्युच्यते। अत्र व्यवहितं चात्र लघु चङ् परं वर्तते। व्यवहितं कथं वर्तते? अत्र यतोहि अत्र मध्ये तत्र व्यवधानं वर्तते। यद्यपि चङ् परे लघु अत्र ग इति भवति तर्हि व्यवधानं कस्य अत्र स्यात्? अत्र तदा उच्यते अत्र जकारस्य व्यवधानं जा घटकस्य आकारस्य जा इत्यस्य अतः अत्र न भवति। तर्हि अत्र प्रश्नः भवति लघुनि चङ् परे इत्युच्यते व्यवहितं चात्र लघु चङ् परं गृह्यते इहापि तर्हि न प्राप्नोति अचीकरत् अजीहरत् अत्र कथं स्यात्? तदा उच्यते वचनात् भविष्यति। वचनसामर्थ्यात् तत्र स्यात्। तर्हि यदा वचनसामर्थ्यात् अत्र अचीकरत् अजीहरत् इत्यत्र भवति तर्हि अज जागरत् इत्यत्रापि स्यात्। तदा उच्यते अत्र न भवति। कथमिति? येनाप्यवधानं तेन व्यवहितेऽपि वचन प्रामाण्यात् अत्र एतस्य प्रवृत्तिर्न स्यात्। प्रश्नः भवति अत्र केन न अव्यवधानं वर्तते? आवश्यकार्थकं व्यवधानं केन अत्र न भवति? उच्यते वर्णेन। एतेन पुनः संघातेन व्यवधानं भवति
न भवति च। एवमेव अत्र तादृशं व्यवधानमत्र वर्तते। अत्र तावत् व्यवधानं वर्तते। अतः अत्र अधिकस्य व्यवधानस्य सत्त्वात् अत्र एतस्य प्रवृत्तिर्न भवति। एतेन पुनः संघातेन व्यवधानं भवति। जाग्री इति स्वरूपं तस्य वर्तते। तथा भूतं व्याख्यानं तत्र स्वरूपं वर्तते। केवलं गा इत्यस्य स्वरूपं नास्ति। तदा उच्यते, यदा एवं उच्यते तर्हि अचिक्षणत्, अत्र क्षणधातुः अत्रापि न प्राप्नोति। तदा उच्यते एवं तर्हि आचार्यप्रवृत्तिर्ज्ञापयति भवति एवं जातीयकानाम् इत्त्वम्। एवं जातीयकानाम् इत्त्वं भवति सन्नतः इति। कथमिति? यदयम् अस्मृद्रित्वर प्रथमृदस्त्रीस्पृशाम् इति इत्त्वबाधनार्थम् अत्वं शास्ति। अन्यथा इत्त्वं स्यादेव। चेत् तथा स्वरूपं न भवेत् तर्हि इत्त्वस्य प्राप्तिरेव नास्ति। स्वयमेव तत्र अत्वं वर्तते। किमर्थं तत्र अत्वविधानम् अत्र उच्यते? तो यदत्र अत्वविधानं सूत्रकारेण विहितं तद् ज्ञायते एवं जातीयानाम् इत्त्वं भवति एव। एवम् अत्र कल्प्यते। तत्र तावत् अत्र पुनः विचारः भवति। सनबद्भावदीर्घत्वे णेर् णिच उपसंख्यानम्। सनबद्भावदीर्घत्वे अत्र णेः णिच उपसंख्यानम्। णेर् णिचि परे अर्थात् णिजन्तात् णिचि परे भवति कार्यम्। सनबद्भावदीर्घत्वे णेर् णिच उपसंख्यानं कर्तव्यम्। यथा वादितवन्तं प्रयोजितवान् अविवदत् दीणां परिवादकेन। अत्र णिज्द्वयं वर्तते। तर्हि अत्र कथं स्यात्? अविवदत् इति कथं स्यात्? अर्थात् सनतः इति सनबद्भावात् सनतः इति इत्त्वम् अनन्तरं दीर्घो इति दीर्घः इति कथं स्यात्? तत्र प्रश्नः भवति, किं काम पूर्णः न सिद्ध्यति? किं कारणमत्र स्यात्? णिच् परे वर्तते तर्हि स्यादेव अत्र सनबद्भावः। तदा उच्यते णिज्द्वयम्। तत्र एकेनैव णिचा भाव्यं। अत्र णिज्द्वयं वर्तते। णिचा व्यवहितत्वात् तत्र न स्यात्। तदा उच्यते एकस्य णेर्लोपः भवति णेर् सूत्रेण। तो लोपे कृते तत्र व्यवधानं नास्ति इत्यर्थः। कथं तत्र उच्यते? तदा उच्यते तदपि व्यवधानं स्यात्। कथमपि स्थानिवद्भावात् व्यवधानमेव। अत्र स्थानिवद्भावः स्यात्। प्रतिषिध्यते अत्र अस्थानिवद्भावः। दीर्घ प्रति न स्थानिवत्। यतो हि अत्र अस्थानिवद्भावः केन सूत्रेण प्राप्यते? तर्हि अचःपरस्य पूर्वितो इति सूत्रम्। तत्र नपदान् द्विर्वचन वरे लोप सर्व सवर्ण अनुस्वार दीर्घ जश्चर विधि दीर्घ विधि वर्तते। अत्र स्थानिवद्भावस्य प्रतिषेधः स्यात्। तदा उच्यते भवतु नाम स्थानिवद्भावस्य निषेधः, किन्तु अग्लोपत्वं तत्र स्यात्। अनग्लोप इति प्रतिषेधः प्राप्नोति। वृद्धौ कृतायां लोपः तन्न अग्लोपमपि अंगं भवति। भवान् कथयति अनग्लोपित्वात् इकारस्य णेर् अत्र लोपः भवति। णि घटकः अत्र इकारः एव अवशिष्यते। तस्य लोपः भवति कृत्वा अग्लोपित्वम् आयाति। इकारस्य अक् प्रत्याहारे सत्त्वात्। तदा उच्यते एवं नास्ति भो, अत्र तु वृद्धिर्भवति। वृद्धौ कृतायां तत्र इकारः ऐकारः भवति। तस्य लोपः भवति। ऐकारः तु अक् प्रत्याहारे नास्ति इति कृत्वा अत्र अग्लोपित्वम् अपि नास्ति। सोऽपि निषेधः अत्र न प्रवर्तेत। वृद्धौ कृतायां लोपः तन्नाग्लोपि अंगं भवति। अत्र प्रश्नः जायते, अत्र किं करणीयं? लोपो वा क्रियतां वृद्धिः वा क्रियताम्? ये तर्हि इदं सम्प्रदार्यं वृद्धिः क्रियतां लोप इति किमत्र कर्तव्यम्? भाष्यकारः कथयति परत्वात् तत्र वृद्धिरेव भवति। तदा उच्यते वृद्धिर्भवतु नाम
परत्वाद वृद्धि किंतु लोपस्तु नित्यः कृतेपि वृद्धौ प्राप्नोति अकृते प्राप्नोति कृताकृत प्रसंगो विधिर्नित्यः तर्हि नित्यः लोपः कृताय वृद्धौ प्राप्नोति अकृताय तदा उच्यते एव नास्ति भो लोपोऽपि अनित्यः वर्तते कथमिति शब्दान्तरस्य प्राप्नोन् विधिरनित्यः अत्र वृद्धौ कृतां यदा लोपः भवति तदा इकारस्य लोपः भवति वृद्धौ कृतायां यदा भवति तर्हि ऐकारस्य लोपः भवति तेन अन्यस्य कृतायां वृद्धौ प्राप्नोति अन्यस्य अकृतायाम् अतएव शब्दान्तरस्य प्राप्नोति विधिरनित्यः इति कृत्वा अत्र लोपोऽपि अनित्यः भवति यदा लोपोऽपि अनित्यः वृद्धिरपि अनित्यः तर्हि परत्वात् वृद्धिर्भवति उभयोः अनित्ययोः परत्वात् वृद्धिः वृद्धौ कृतायां लोपः तत्र अनगलोप्यंगम भवति अनगलोप्यत्यात् अंगम भवति तदा उच्यते एतद् विषये अयो अत्र अपरोपि अत्र वार्तिक विशेषः वर्तते मीमादीनां तु लोप प्रसंगः मीमादीनां विलोपः प्राप्त अमीममत् अत्रापि लोप प्रसंगः स्यात् तदुच्यते तथा न कथमिति सिद्धं तु रूपातिदेशः तो रूपातिदेशः भवति धर्मातिदेशः रूपातिदेशः रूपातिदेशः तत्र शब्दस्वरूपस्य देशः भवति कथं ज्ञायते रूपातिदेशः भवति सिद्धमेतत् कथं रूपातिदेशः तत् रूपादेशो अयं सनि यादृशम् अभ्यास रूपं तत्सद्भावेन अतिदिश्यते सनि परे यादृशम् अभ्यास रूपं भवति तत्सन्वद्भावेन तस्य रूपस्य अत्र अतिदेशः भवति न च मीमादीनां सनि अभ्यास रूपम् अस्ति मीमादीनां सनि अभ्यास रूपम् अस्त्येव नहीं अतएव अत्रापि तथा भवति अथवा अंगन्यत्वाद् वा सिद्धम् अथवा ण्यन्तम् एतत् अंगम् अन्यत् एतत् ण्यन्तम् अंगम् अन्यत् भवति लोपे च कृते अन्यत् अंगम् भवति तर्हि स्थानीयत् भावात् अंगम् अन्यत् जायते तर्हि प्रश्नः भवति तर्हि कथम् अजिज्ञपत् इति रूपं कथं स्यात् ज्ञप् धातुः उच्यते अत्र संज्ञपीड्यन्तस्यैव उपादानम् आज ज्ञप्पृधामीत् इत्यत्र ण्यन्तस्य उपादानं भवति अग्रे तावत् भाष्यकारः कथयति अत्र अंगान्यत्वाभावात् अभ्यासलोपः स्यात् तर्हि परिहारः कात्र स्यात् तस्मात् पूर्व एव परिहारः सिद्धं तु रूपातिदेशात् तत्र सिद्धं भवति अत्र तावत् कश्चन विचारः नागेश कैयटेन अत्र कृतः वर्तते अंगन्यत्वादिति इति अत्र वाक्यमादाय अत्र कैयटः कथयति मीमादीनाम् अंगानाम् अभ्यासलोपः विहितः अयं तु अभ्यासः ण्यन्तानाम् इति न लुप्यते अन्यतु इत्यादिना पुनः कथयति अन्यतु व्याचक्षते चंग परेणौ यदंगम तस्य तद अभ्यास सन्वद्भाव विधीयते णौ मीमादीनि एव अंगानि युकस्तत् भक्तत्वात् तद्ग्रहणेन ग्रहणात् ये तो आगमः वर्तते यदागमः तद्ग्रहणे ग्रहणते कृत्वा तस्यापि ग्रहणं स्यात् तस्मात् अंगान्यत्वात् इत्यस्य अयम् अर्थः येषाम् अंगानाम् अच ईशादिर्विधीयते तद अभ्यासस्य अत्र ग्रहणात् विषयाधारणात् लोपो नान्येषाम् ईशादिरहितानाम् अमीमपत् इत्यादौ च धातोः सन्वद्भावादि साध्यभावात् अभ्यासलोपस्य अभावः भवति साधित्वाभावः अथ वा सकारादौ सनि अभ्यासस्य लोपः विहितः न सन्मात्रे सनि सन्मात्रे सनि अभ्यास लोपः विहितः न सन्मात्रे सामान्यातिदेशे विशेषानादेशः सामान्य विशेषस्य अतिदेशः भवति अत्र लोपः भावः तो एवं रूपेण सूत्रमिदं भगवता भाष्यकारेण सम्यक्तया व्याख्यातम्
अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतम, जयतु भारत।